ॐ श्री गणेशाय नमः। अथ श्री शिवगौरी स्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकै करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशालुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशबराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं
योगी जनप्रियं भक्तानुकंपिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिवासपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिवासाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशबराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं
चतुर्बाहुमुदाराङ्गम् प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिवासपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशालुहस्तम् अन्नप्रदां वीक्ष्य महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिवासाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव
अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिवासपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम्
दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिवासपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशालुहस्तम् अन्नप्रदां वीक्ष्य महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिवासाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ
जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिवासपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्धवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपाक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्यमुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं
कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशालुहस्तम् अन्नप्रदां वीक्ष्य महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसं बालारुणसमुद्युतिं
पाशाङ्कुशबराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिवासपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्धवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्ना अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशालुहस्तम् अन्नप्रदां वीक्षमुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवीन्द्रचूडाम्
अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशबराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्।